गूढ़ं वसुदेव गिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गत होरा तत्वो गर्ग मुनिः त्वद्गृहं विभो गतवान् नन्दोथ नन्दितात्मा वृन्दिष्टम् मानयन्नमुं यमिना मन्दस्मिताद्रमूचे त्वत्संस्कारान् विधातुम् उत्सुकधीः यदुवंशाचार्यत्वात् सुनिवृतम् इदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो हि अनन्तनाम्नो वा इति नूनम् गर्गमुनिश्चक्रे तव नाम नामरहसि विभो कृषिदातुणकाराभ्याम् सत्तानन्दात्मताम् किलाबिलपत् जगदघकर्षित्वम् वा कथयद् ऋषिः कृष्णनाम ते व्यतनोत् अन्यांश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावम् न्यगदत् त्वाम् अप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे मुह्यति सहम सनमायिकैः पुनः शोकैः दृह्यति यः स तु नश्येदिति अवदत्ते महत्वम् ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकम् अमलपदम् श्रोष्यति सुविमलकीर्तिः अस्येति भवद्विभूतिम् ऋषिरुचे अमुनैव सर्वदुर्गम् तरितास्त कृतास्तमत्र तिष्ठद्वम् हरिरेवेति अभिलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः गर्गेत निर्गतेऽस्मिन् नन्दित नन्दादि नन्द्यमानस्त्वम् मद्गदमुद्गदकरुणो निर्गमय श्रीमरुत्पुराधीश नारायण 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 नारायण